ओम श्री गणेशाय नमः। अथ ऋणमोचन महागणपति स्तोत्रम् विनियोगः। ओम अस्य श्री ऋणमोचन महागणपति स्तोत्र मंत्रस्य शुक्राचार्य ऋषिः अनुष्टुप छन्दः। ऋणमोचक श्री महागणपतिर्देवता। मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ गणपति ध्यानम्। ओम रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ओम गणपतये नमः। अथ स्तोत्रम्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपति स्तोत्रम्। ओम श्री गणेशाय नमः। अथ ऋणमोचन महागणपति स्तोत्रम् विनियोगः। ओम अस्य श्री ऋणमोचन महागणपति स्तोत्र मंत्रस्य शुक्राचार्य ऋषिः अनुष्टुप छन्दः। ऋणमोचक श्री महागणपतिर्देवता। मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ गणपति ध्यानम्। ओम रक्तांगं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ओम गणपतये नमः। अथ स्तोत्रम्। ओम स्मरामि देवदेवेशं
वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋणमोचन महागणपतिस्तोत्रम् ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप्छन्दः ऋणमोचक श्रीमहागणपतिर्देवता मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं
नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप्छन्दः। ऋणमोचक श्रीमहागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप्छन्दः। ऋणमोचक
श्रीमहागणपतिर्देवता मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम्। विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप्छन्दः। ऋणमोचक श्रीमहागणपतिर्देवता मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं
महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप्छन्दः ऋणमोचक श्रीमहागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये।
भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यान्तरेणेव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः ऋणमोचक श्रीमहागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यान्तरेणेव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः ऋणमोचक श्रीमहागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः
क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्रीगणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम्। विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः ऋणमोचक श्रीमहागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं
कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यान्तरेणेव ऋणमुक्तो भविष्यति इति श्री ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्री गणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः ऋणमोचक श्रीमहागणपतिर्देवता मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यान्तरेणेव ऋणमुक्तो भविष्यति इति श्री
ऋणमोचन महागणपतिस्तोत्रम्। ॐ श्रीगणेशाय नमः। अथ ऋणमोचन महागणपतिस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः ऋणमोचक श्रीमहागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ गणपतिध्यानम्। ॐ रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्ठा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ गङ्गणपतये नमः। अथ स्तोत्रम्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देव नमामि ऋणमुक्तये। सर्वसर्वात्मकं सर्वं वर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यान्तरेणेव ऋणमुक्तो भविष्यति। इति श्री ऋणमोचन महागणपतिस्तोत्रम्।